ఏక దంతస్తోత్రం గృత్సమదవాచ मदासुरः प्रणम्यादौ परशुं यमसन्निबं तुष्टावविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात् मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष शरणागतम् अतस्त्वां प्रणं येव ज्योतिरूपं महातद्भुतं रक्ष माम्बयभीतं वै शरणागतवत्सल कालरूपस्त्वमेव मे वेह महाप्रलयसूचकः कः समर्थश्च ते वेग सह निदेहधारकः नमस्ते एकदन्ताय कदन्ताय मायामायिकरूपिणे सदा ब्रह्म गणेशाय नमो नमः मूषकारूढरूपाय मूषकद्विजिने नमः सर्वत्रसंस्थितायैव बन्धहीनाय ते नमः चतुर्बाहुदरायैव लम्बोदरसुरूपिणे नाभिशेषाय वैतुभ्यं हे रम्भाय नमो नमः चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः अनन्तविभवायैवानन्त मायाप्रचालकभक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः योगिनां योगदात्रे ते योगानां पतये नमः योगाकारस्वरूपाय हेकदन्ताय प्रदारिणे मायाकारं शरीरं ते एकशब्दः प्रकृत्यते दत्तसत्तामयस्तत्र मस्तकस्ते नमो नमः मायासत्ता विहीनस्त्वं तयोर्योगधरस्तथा कस्त्वं स्तोतुं समर्थः स्यात् तस्ते वै नमो नमः शरणागतपालाय गतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः रक्ष मामे शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च